రాధేకృష్ణ. ఓం శ్రీ గురుభ్యో నమః. శ్రీమన్నారాయణీయం దశకం నంబర్ 78. ద్వారకావాసః రుక్మిణీ సందేశ ప్రాప్తిశ్చ. ట్యూన్ కల్యతాం. త్రిదశ వర్ధగి వర్ధిత కౌశలం త్రిదశ దత్త సమస్త విభూతిమత్ జలతి మధ్యగతం త్వమభూషయో నవపురం వపురంజిత రోచిషా దదుషి రేవత భూపృతిరేవతి హలభృతే తనయా విదిశాసనాత్ महितमुत्सव घोषमपूपुषः समुदितैर्मुदितैः सह यादवैः अत विदर्पसुतां खलु रुक्मिणीं प्रणयिनीं त्वयि देव सहोदरः स्वयमदित्सत चेति महीभुजे स्वतमसा तमसाधुमुपाश्रयन् चिरधृतप्रणया त्वयि बालिका सपदि काङ्क्षितपङ्कसमाकुलां तव निवेदयितुं द्विजमादिशत् स्वकदनं कदनङ्गविनिर्मितं द्विजसुतोऽपि चतुर्नमुपाययौ तव पुरं हि दुरासतम् मुदमवाप च सादरपूजितः स भवतापहृता स्वयं स च भवन्तमवोचत कुण्डिने नृपसुता खलु राजति रुक्मिणी त्वयि समुत्सुकया निज धीरता रहितया हितया प्रहितोऽस्म्यहं तव हृतास्मि पुरैव गुणैरहं हरति मां किल चेति नृपोतुनाम् अयि कृपालय पालय मामिति प्रजगते जगदेकपदे तया अशरणां यदि मां त्वमुपेक्षसे सपति जीवितमेव जगाम्यहम् इति गिरासुतनोरतनोद्भृशं सुहृदयं हृदयं तव कातरम् आगतयस्त्वमतैनमये सखे तदधिका मम मन्मथवेदना नृपसमक्षमुपेत्य हराम्यहं तदयितां दयितामसि ते क्षणां प्रमुदितेन च तेन समं तदा रथगतो लघुकुण्डिनमेयुवान् गुरुमरुत्पुरनायक मे भवान् विदनुतां तनुतां निखिलापदाम्.